ते अस्तु भगवन्विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः न मो हिरण्यवाहवेशे नान्ये दिशां च नमो भो नमो वृक्षेभ्यो हरिगेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जरायत्विषीमते पथीनां पतये नमो नमो विं याधिनेन्नानां पतये नमो नमो हरिगेशायोपवीतिने पुष्टानां नमो भो नमोपश्चेत्यै जगताम् पत येन नमो रुद्राजा तदा विने क्षेत्राणां पत येन वो नमः सूताया